बबरी निवासिनः सपरिवारस्य श्री श्री श्रीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी सपरिवार श्री श्री श्रीमान संकल्प जैन जी सपरिवार श्री श्री श्रीमान आदर्श जैन जी सपरिवार श्री श्री श्रीमान अभिषेक कृपाल जैन जी सपरिवार से एवं संस्थान मैदान के समस्त पशु पक्षियों के आरोग्यार्थम एवं संस्थान मैदान संस्था सपरिवारस्य एवं सकल दिगंबर जैन समाजस्य एवं प्राणी मात्रस्य सर्व व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। श्री जिनाभिषेक पूजन प्रसाद अस्माकं सेवकानां सर्वदोष शोक शोक पीडा विनाशनं भवतु भवतु भवतु। ॐ नमो रति भगवते प्रक्षीणाय दुष्करोषाय दिव्यतेजमूर्तये नमः। श्री शांतिनाथ शांतिकराय सर्वविघ्नप्रणाशनाय सर्वरोगात्मृत्युविनाशनाय सर्वन्तक्षत्रुपद्रवनाशनाय सर्वारिष्ट शांतिकराय ॐ ह्रां ह्रीं ह्रूं गंगा अस्य अवसरः मम सर्वेण शान्तिं कुरु कुरु मम सर्वदुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। अभिषेक कार्यकस्मामं छन्दसि रतिकामं बलिकामं क्रोधपापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराज्यभयं सर्वचौरदुष्टभयं सर्व।